श्री हनुमत्सूक्तम्। श्रीमन्तो सर्वलक्षणसम्पन्नो जयप्रदः सर्वाभरणभूषित उदारो महोन्नतोष्ट्रारूढ केसरी प्रियनन्दनो वायुतनुजो यथेच्छं पम्पातीरविहारी गन्धमादन सञ्चारि हेम प्राकाराञ्चित कनक कदलीवनान्तर निवासी परमात्मा वने चर शाप विमोचनो हेम कनकवर्णो नानारत्नखचिताममूल्यां मेखलां च स्वर्णोपवीतम् कौशेयवस्त्रं च बिभ्राणः सनातनो परमपुरुषो महाबलो अप्रमेय प्रतापशाली रजितवर्णः शुद्धस्फटिकसङ्काशः पञ्चवदनः पञ्चदशनेत्रः सकलदिव्यास्त्रधारी श्रीसुवर्चलारमणो महेन्द्राद्यष्टदिक्पालक त्रयस्त्रिंशद्गीर्वाणमुनिगणगन्धर्वयक्षकिन्नरपन्नगासुरपूजित पादपद्मयुगलनानावर्णकामरूपः कामचारी योगिधेय श्रीहनुमान् आञ्जनेयः विराट्रूपी विश्वात्मा विश्वरूप पवननन्दन पार्वती पुत्र ईश्वरतनूजः सकलमनोरथान्नो ददातु। श्रीमन्तो सर्वलक्षणसम्पन्नो जयप्रदः सर्वाभरणभूषित उदारो महोन्नतोष्ट्रारूढ केसरी प्रियनन्दनो वायुतनुजो यथेच्छं पम्पातीरविहारी गन्धमादन सञ्चारि हेम प्राकाराञ्चित कनक कदलीवनान्तर निवासी परमात्मा वने चर शाप विमोचनो हेम कनकवर्णो नानारत्नखचिताममूल्यां मेखलां च स्वर्णोपवीतम् कौशेयवस्त्रं च बिभ्राणः सनातनो परमपुरुषो महाबलो अप्रमेय प्रतापशाली रजितवर्णः शुद्धस्फटिकसङ्काशः पञ्चवदनः पञ्चदशनेत्रः सकलदिव्यास्त्रधारी श्रीसुवर्चलारमणो महेन्द्राद्यष्टदिक्पालक त्रयस्त्रिंशद्गीर्वाणमुनिगणगन्धर्वयक्षकिन्नरपन्नगासुरपूजित पादपद्मयुगलनानावर्णकामरूपः कामचारी योगिधेय श्रीहनुमान् आञ्जनेयः विराट्रूपी विश्वात्मा विश्वरूप पवननन्दन पार्वती पुत्र ईश्वरतनूजः सकलमनोरथान्नो ददातु। गुणवन्तो सर्वलक्षणसम्पन्नो जयप्रदः। सर्वाभरणभूषित उदारो महोन्नतोष्ट्रारूढ। केसरी प्रियनन्दनो वायुतनुजो यथेच्छं पम्पातीरविहारी। गन्धमादन सञ्चारि हेम प्राकाराञ्चित कनक कदली वनान्तर निवासी। परमात्मा वने चर शाप विमोचनो हेम कनक वर्णो नानारत्न खचिताममूल्यां मेखलाञ्च स्वर्णोपवीतम्। कौशेयवस्त्रं च बिभ्राणः सनातनो परमपुरुषो। महाबलो अप्रमेय प्रतापशाली रजितवर्णः। शुद्धस्फटिकसङ्काशः पञ्चवदनः पञ्चदशनेत्रः सकलदिव्यास्त्रधारी। श्रीसुवर्चलारमणो महेन्द्राद्यष्टदिक्पालक। त्रयस्त्रिंशद्गीर्वाणमुनिगणगन्धर्वयक्षकिन्नरपन्नगासुरपूजित। पादपद्मयुगलनानावर्णकामरूपः। कामचारी योगिधेय श्रीहनुमान्। आञ्जनेयः विराट्रूपी विश्वात्मा विश्वरूप पवननन्दन पार्वती पुत्र ईश्वरतनूजः सकलमनोरथान्नो ददातु। इदं श्रीहनुमत्सूक्तं यो धीमानेकवारं पठेद्यदि सर्वेभ्यः पापेभ्यो विमुक्तो भूयात्।